तस्मै मृणाल धवलेन। तस्मै मृणाल धवलेन। सहस्रशीर्ष्णा। सहस्रशीर्ष्णा। रूपेण बद्धनुतिसिद्ध। रूपेण बद्धनुतिसिद्ध। गणावृतेन। गणावृतेन। प्रादुर्भवन्नचिरतो। प्रादुर्भवन्नचिरतो। नुतिभिः प्रसन्नो। नुतिभिः प्रसन्नो। दत्त्वात्मतत्त्वम् अनुगृह्य। दत्त्वात्मतत्त्वम् अनुगृह्य। तिरोदधाथ। तिरोदधाथ। Now again let us repeat. तस्मै मृणाल धवलेन। तस्मै मृणाल धवलेन। सहस्रशीर्ष्णा। सहस्रशीर्ष्णा। रूपेण बद्धनुतिसिद्ध। रूपेण बद्धनुतिसिद्ध। गणावृतेन। गणावृतेन। प्रादुर्भवन्नचिरतो। प्रादुर्भवन्नचिरतो। नुतिभिः प्रसन्नो। नुतिभिः प्रसन्नो। दत्त्वात्मतत्त्वम् अनुगृह्य। दत्त्वात्मतत्त्वम् अनुगृह्य। तिरोदधाथ। तिरोदधाथ। Now let us sing line by line slowly. तस्मै मृणाल धवलेन। सहस्रशीर्ष्णा। तस्मै मृणाल धवलेन। सहस्रशीर्ष्णा। रूपेण बद्धनुतिसिद्ध। गणावृतेन। रूपेण बद्धनुतिसिद्ध। गणावृतेन। प्रादुर्भवन्नचिरतो। नुतिभिः प्रसन्नो। प्रादुर्भवन्नचिरतो। नुतिभिः प्रसन्नो। दत्त्वात्मतत्त्वम् अनुगृह्य। तिरोदधाथ। दत्त्वात्मतत्त्वम् अनुगृह्य। तिरोदधाथ। Now again let us sing line by line slowly. तस्मै मृणाल धवलेन। सहस्रशीर्ष्णा। तस्मै मृणाल धवलेन। सहस्रशीर्ष्णा। रूपेण बद्धनुतिसिद्ध। गणावृतेन। रूपेण बद्धनुतिसिद्ध। गणावृतेन। प्रादुर्भवन्नचिरतो। नुतिभिः प्रसन्नो। प्रादुर्भवन्नचिरतो। नुतिभिः प्रसन्नो। दत्त्वात्मतत्त्वम् अनुगृह्य। तिरोदधाथ। दत्त्वात्मतत्त्वम् अनुगृह्य। तिरोदधाथ। Now let us sing the full sloka slowly. तस्मै मृणाल धवलेन सहस्रशीर्ष्णा रूपेण बद्ध नुतिसिद्ध गणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नो दत्त्वात्मतत्त्वम् अनुगृह्य तिरोदधाथ. Now again let us repeat the full sloka. तस्मै मृणाल धवलेन सहस्रशीर्ष्णा रूपेण बद्ध नुतिसिद्ध गणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नो दत्त्वात्मतत्त्वम् अनुगृह्य तिरोदधाथ. And now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नो दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. गुरुवायूरप्पा चरणम्.